ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ द्वादश स्कन्धः प्रथमोऽध्यायः। राजोवाच स्वधामानो गते कृष्णे यदुवंश विभूषणे कस्य वंशो भवत् पृथिव्यामेतदा चक्ष्वमि मुने। श्रीशुक उवाच योऽन्त्यः पुरन्दयो नाम भाव्यो बाहद्रथो नृपा। तस्यामात्यस्तु शुनको हत्वा स्वामिनमात्मजा। प्रद्योतसंयम राजानं कर्ता यत्पालकः सुतः। विशाखायूपस्ततपुत्रो भविता राजकस्ततः। नन्दिवर्धनस्तत्पुत्रा पंच प्रद्योतना इमे। अष्टत्रिंशोत्तरशतं भोक्ष्यन्ति पृथिवीं नृपा। शिशुनागस्ततो भाव्यः काकवर्णस्तु तत्सुतः। क्षेमधर्मा तस्य सुता क्षेत्रज्ञा क्षेमधर्मजः। विधिसारः सुतस्तस्या जातशत्रुर्भविष्यति। दर्भकस्तत्सुतो भावे दर्भकस्या जयः स्मृतः। नन्दिवर्धन आजेय महानन्दे सुतस्ततः। शिशुनागादशैवैते षष्ट्युत्तरशतत्रया। समाभोक्ष्यन्ति पृथिवीं कुरुश्रेष्ठा कलौ नृपा। महानन्दीसुतो राजन् शूद्री गर्भोद्भवो बली। महापद्मपतिः कश्चिन्नन्दाक्षत्रविनाशकृत। ततो नृपा भविष्यन्ति शूद्रप्राया स्वधार्मिका। स एकच्छत्रां पृथिवीमनुलङ्घितशासनः। शासिष्यति महापद्मो द्वितीया एव भार्गवः। तस्य चाष्टौ भविष्यन्ति सुमाल्यप्रमुखा सुता। यैमां भोक्ष्यन्ति महीं राजानस्मा शतं समा। नवनन्दान् द्विजा कश्चित् प्रपन्नानुद्धरिष्यति। तेषामभावे जगति मौर्या भोक्ष्यन्ति वै कलौ। स एव चन्द्रगुप्तं वै द्विजो राज्येऽभिषेक्ष्यति। तत्सुतो वारिसारस्तो ततश्चाशोकवर्धनः। सुयसा भविता तस्या संगता सुयसा सुतः।
शालिशुकस्ततस्तस्य सोमशर्मा भविष्यति शतधनवा ततस्तस्य भविता यत्तद्बृहद्रथः मौर्या ये ते दश नृपा सप्तत्रिंशच्छतोत्तरा समाभोज्यन्ति पृथिवीं कलौ कुरुकुलोद्भवः हत्वा व्रियाद्रथं मौर्यां तस्य सेनापतिः कलौ पुष्पमित्रस्तु शुङ्गाहुवः स्वयं राज्यं करिष्यति अग्निमित्रस्ततस्तस्मा सुज्येष्ठोऽथ भविष्यति वसुमित्रो भद्रकश्च पुलिन्दो भविता ततः ततो घोषासुतस्तस्मा वज्रमित्रो भविष्यति ततो भागवतस्तस्मा देवभूतिरिति श्रुतः शुङ्गादशैते भोक्ष्यन्ति भूमिं वर्षशताधिका ततः कण्डवानियं भूमिर्यास्यत्यल्पगुणान् नृपा शुङ्गमहत्वा देवभूतिं कण्डो मात्यस्तु कामिना स्वयं करिष्यति राज्यं वसुदेवो महामतिः तस्य पुत्रस्तु भूमित्रस्तस्य नारायणः सुतः नारायणस्य भविता सुशर्मा नाम विश्रुतः काण्डवायनाय मे भूमिं चत्वारिंशच्च पञ्च च शतानि त्रीणि भोक्ष्यन्ति वर्षाणां च कलौ युगे हत्वा काण्डवं सुशर्माणां तद्भृत्यो वृषलो बली गां भोक्ष्यत्यन्ध्रजातीया कश्चित् कालमसत्तमः कृष्णनामाथ तद्भ्राता भविता पृथ्वीपतिः श्रीशान्तकर्णस्ततपुत्रा पौर्णमासस्तु तत्सुतः लम्बोदरस्तु ततपुत्र तस्मा चिबिलको नृपः मेघस्वातेश्चिबिलिका दटमानस्तु तस्य च अनिष्टकर्माहालेया तलकस्तस्य चात्मजः पुरेशभीरस्ततपुत्र ततो राजा सुनन्दनः चकोरो बहवो यत्र शिवस्वातिररिन्दमः तस्यापि गोमती पुत्रा पुरीमान् भविता ततः मेधः शिरा शिवस्कन्दो यज्ञश्रीस्तत्सुतस्ततः
विजयस्तसुतो भाव्य चन्द्रविज्ञासलोमधिः एते त्रिंशन्नृपतय चत्वार्यब्दशतानि च षट्पञ्चाशच्च पृथिवीं भोक्ष्यन्ति कुरु नन्दन सप्ताभिरा आवभृत्या दशगर्दभिनो नृपा कंका षोडश भूपाला भविष्यन्त्यतिलोलुपा ततोष्टौ यवना भाव्य चतुर्दशतुरुष्कका भूयो दश गुरुण्डाश्च मौना एकादशैव तु एते भोषन्ति पृथिवीं दशवर्षशतानि च नवाधिकां च नवतिं मौना एकादशक्षिते भोक्ष्यन्त्यब्दशतान्यङ्गा त्रीणि तैः संस्थिते ततः किलकिलायां नृपतय भूतनन्दोऽथ वद्गिरिः शिशुनन्दिश्च तद्भ्राता यशोनन्दिः प्रवीरकः इत्येते वै वर्षशतां भविष्यन्त्यधिकानि षट् तेषां त्रयोदशसुता भवितारश्च बालिका पुष्पमित्रोऽथ राजन्यो दुर्मित्रो स्यात् तथैव च एककाला इमे भूपा सप्तान्धरा सप्तकोसला विदुरपतयो भाव्या निषधास्तत एव हि मागधानां तु भविता विश्वस्फोर्जे पुरञ्जयः करिष्यत्यपरो वर्णान् पुलिन्द यदुमद्रकान् प्रजाश्च ब्रह्म भूयिष्ठा स्थापयिष्यति दुर्मतिः वीर्यवान् छत्रमुत्साद्य पद्मवत्या सवै पुरी अनुगंगा महाप्रयागं गुप्तां भोक्षति मेदिनी सौराष्ट्रावन्त्या भीराश्च सूरा अर्बुदमालवा भ्रात्या द्विजा भविष्यन्ति श्रूद्रप्राया जनाधिपा सिन्धोतटं चन्द्रभागां कौन्तीं काश्मीरमण्डलम् भोक्ष्यन्ति शूद्रा भ्रात्याद्या म्लेच्छाश्च ब्रह्मवर्चसः तुल्यकाला इमे राजन् म्लेच्छप्रायाश्च भूभृतः इति धर्मानृतपरा फल्गुदास्ति ब्रह्मण्यवः स्त्रीबालको द्विजघ्नाश्च
क्षुधितास्तमितः प्रायाल्पसत्त्वाल्पकायुषः असंस्कृता क्रियाहीना रजसा तमसावृता प्रजास्ते भक्षयिष्यन्ते म्लेच्छाराजन्यरूपिणः तन्नाथास्ते जनपदा तच्छीलाचारवादिनः अन्योन्यतो राजभिश्चाक्षयं यास्यन्ति पीडिताः स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे प्रथमोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणताक्लेशनाशाय गोविन्दाय नमो नमः। बोलिए भागवत भगवान की